ఓం శ్రీ పరమాత్మనే నమః. 35వ దశకము. ఛందస్సు శ్రద్ధర. నీత సుగ్రీవమైత్రీం తదను హనుమతాదుందుభెः గాయముచ్చైః క్షిప్త్వాంగుష్ఠేన భూయో లులువిధయుగపత్పత్రినా సప్తసాలాన్ హత్వా సుగ్రీవగాతోద్యతమతులబలం వాలినం వ్యాజవృత్యాం వర్షావేలామనైషీర్విరహతరలితస్త్వం జమతంగాశ్రమాంతే సుగ్రీవేనానుజోక్త్యా సభయమభియతా వ్యూహితాం వ్యాహినీం తాం వృక్షాణాం వీక్ష దిక్షు దయితామార్గనాయావనమ్రాం సందేశం చాంగులీయం పవనసుతకరే ప్రాదృశో మోదశాली మార్గే మార్గే మమార్గే కపిభిరపి తదా త్వత్ప్రియా సప్రయాసైः त्वद्वार्ता कर्णनोद्यद्गरुदुरुजव सम्पाति सम्पाति वाक्यप्रोतिन्नार्नोधिरन्तर्नगरि जनकजां वीक्ष दत्त्वाङ्गुलीयं प्रक्षुध्यो ध्यानमक्षक्षपनचरणसोढबन्धो दशास्यं दृष्ट्वा प्लुष्ट्वा च लङ्कां झटिति स हनुमान् मौलिरत्नं ददौ ते। त्वं सुग्रीवां गदादिप्रबलकपिचमूचक्रविक्रान्तभूमि चक्रोऽभिक्रम्य पारे जलधिनिशिचरेन्द्रानुजा श्रीयमानः तत्प्रोक्तां शत्रुवार्तां रहसि निशमयन् प्रार्थना पार्थरोषप्रास्ताग्नेयास्त्रतेजस्रसदुदधिगिरालब्धवान् मध्यमार्गम् कीशैराशान्तरोपाहृतगिरिनिकरैः सेतुमाधाप्ययातो यातुन्यामद्यदंष्ट्रानकशिरशिलासालशस्त्रैः स्वसैन्यैः व्याकुर्वन् सानुजस्त्वं समरभुवि परं विक्रमं शक्रजेत्रा वेगानागास्त्रबद्धः पतकपदिगरिन्मारुतैर्मोजितो भूः सौमित्रिस्त्वत्र शक्तिप्रहृतिगलदसुर्वातजानीतशैलघ्राणात् प्राणानुपेतो व्यकृणुत सुकृतिश्लाघिनं मेघनादं मायाक्षोभेषु वै भीषणवचनहृतस्तम्भनः कुम्भकर्णं सम्प्राप्तं कम्पितोर्वीतलमखिलचमोवक्षिणं व्यक्षिणोस्त्वं गृह्णन् जम्भारिशं प्रेषितरथकवचौ रावणेनाभियुध्यन् ब्रह्मास्त्रेणास्य बिन्दन् गलततिमबलामग्निशुद्धं प्रगृह्णन् देवश्रेणीवरो जीवितसमरभृतैरक्षतैरुक्षसङ्गैः लङ्काभर्ता च साकं निजनगरमगाः सप्रियः पुष्पकेन प्रीतो दिव्याभिषेकैरयुतसमधिकान् वत्सरान् पर्यरंसीः मैथिल्यां पापवाचा शिव शिव किरतां गर्भिणीमभ्यहासीः शत्रुघ्नेनार्दयित्वा लवणनिशिचरं प्रार्थय शूद्रपाशं तावद्वाल्मीकिगेहे कृतवसतिरुपासूतसीतासुतौ ते वाल्मीकेस्त्वत्सुतोद्गापितमधुरकृतेरज्ञया यज्ञवाटे सीतां त्वय्याप्तु कामे क्षितिमविशदौ त्वं च कालार्धितो भूः हेतो सौमित्रिघाती स्वयमथ सरयूमग्ननिःशेषभृत्यैः साकं नाकं प्रयातो निजपदमगमो देव वैकुण्ठमाद्यं सोऽयं मत्यावतारस्तव खलु नियतं मत्यशिक्षार्थमेवं विश्लेष्टार्थिर्निरागस्त्वजनमपि भवेत् कामधर्मातिशक्त्या नो चेत् स्वात्मानुभूते क्व नु तव मनसो विक्रिया चक्रपाणे सत्त्वं सत्त्वैकमूर्ते पवनपुरपते व्याधुनु व्याधितापान् सत्त्वं सत्त्वैकमूर्ते पवनपुरपते व्याधुनु व्याधितापान् सत्त्वं सत्त्वैकमूर्ते पवनपुरपते व्याधुनु व्याधितापान्। जानकीकान्तस्मरणं जय जय राम राम रामचन्द्राय जनकराजजामनोहराय मामकाभीष्टदाय महितमङ्गलं रामचन्द्राय जनकराजजामनोहराय मामकाभीष्टदाय महितमङ्गलं। श्रीहरये नमः।